भक्तिः इति पदं स्मृतिग्रन्थे श्रीमद्भगवद्गीतायां बहुवारं श्रूयते। अतः श्रीमता आदिशङ्करभगवत्पादेन अस्य विवरणं कथम् उक्तम् इति द्रष्टुकामा आसम्। अतः भक्त्या मुक्तिः इति शीर्षके अद्य यथाशक्ति यथामति वक्ष्यामि। श्रीमद् आदिशङ्कराचार्यस्य भाष्यम् अधिकृत्य भक्तिः इत्यस्य पदस्य विविधाः अर्थाः अस्मिन् पत्रे प्रदर्शिताः। दर्शनेषु पुरुषार्थविचारः क्रियते। अद्वैत वेदांत दर्शने मोक्षोपदेशः साधन चतुष्टय संपन्न अधिकारिभ्यः दीयते। नित्यानित्य वस्तु विवेकः विरागः क्षमादिषट्क संपत्तिः मुमुक्षुत्वं चेति साधन चतुष्टयं तेषां मध्ये शमोदम उपरमस्तितिक्षा श्रद्धा समाधानं चेति क्षमादि षट्क संपत्तिः। अत्र मनोनिग्रहः शमः चक्षुरादि वाक्येन्द्रिय निग्रहः गमः स्वधर्मानुष्ठानम् उपरमः शीतोष्ण सुख दुःखादि सहिष्णुत्वं तितिक्षा गुरु वेदांत वाक्यादिषु विश्वासः श्रद्धा चित्तैकाग्रता समाधानं चेति तेषां विवरणं तत्त्वबोधे उक्तम्। मुण्डकोपनिषदि सम्बन्धभाष्ये यैमां ब्रह्मविद्याम् उपयन्ति आत्मभावेन श्रद्धाभक्ति पुरस्सराः सन्तः तेषां गर्भजन्म जरा रोगाद्यनर्थपूगं निशातयति परं वा ब्रह्म गमयति अविद्यादि संसार कारणं च अत्यन्तम् अवसादयति विनाशयति इत्युपनिषत् इति उक्तम्। एवं परमपुरुषार्थाय मोक्षाय साधनचतुष्टयेन सह भक्तेः मुख्यत्वं दृष्टम्। तद् शाङ्करभाष्ये यथा विवृतं तथा पठ्यते। भगवद्गीतायां भक्तिः इति पदस्य ये अर्थाः गत्यन्ता ते अत्र प्रदर्शिताः। मयि चानन्ययोगेन भक्तिरव्यभिचारिणी इत्यस्मिन् श्लोके मां च यो व्यभिचारेण भक्तियोगेन सेवते इत्यस्मिन् श्लोकेऽपि प्रयाणकाले मनसाचलेन भक्त्या युक्तो योगबलेन चैव इत्यस्मिन् श्लोकेऽपि भक्तिः इति पदस्य भजनम् इत्यर्थः शाङ्करभाष्ये दीयते। यैमं परमं गुह्यं मद्भक्तेष्वभिधास्यति भक्तिं मयि परां कृत्वा मामे वैष्यत्य संशयः इत्यत्र भक्तिः इति पदस्य भगवतः परमगुरोः शुश्रूषा इत्यर्थः दीयते। पुरुषः स परः पार्थ भक्त्या लभ्यस्त्वनन्यया इत्यस्मिन् श्लोके भक्तिः इति पदस्य ज्ञानलक्षणम् इत्यर्थः दीयते। भगवद्गीतायामेव भक्तः इति पदस्य विविधाः अर्थाः श्रूयन्ते। क्षिप्रं भवति धर्मात्मा शश्वच्छान्तिं निगच्छति कौन्तेय प्रतिजानीहि न मे भक्तः प्रणश्यति यस्मिन् श्लोके भक्तः इति पदस्य समर्पितान्तरात्मा इत्यर्थः दीयते। एवं सततयुक्ताये भक्तास्त्वां पर्युपासते अत्र भक्ताः इति पदस्य अनन्यशरणाः इति अर्थः दीयते। ये तु धर्म्यामृतमिदं यथोक्तं पर्युपासते श्रद्धाना मत्परमाः भक्तास्तेतीव मे प्रियाः अत्र भक्ताः इति पदस्य उत्तमां परमार्थज्ञानलक्षणां भक्तिम् आश्रिताः इति अर्थः दीयते। एवं भगवद्गीतायां चतुर्विधाः भक्ताः अपि प्रोक्ताः। चतुर्विधा भजन्ते मां जनाः सुकृतिनोऽर्जुन आर्तो जिज्ञासुरर्थार्थी ज्ञानी च भरतर्षभ। अस्मिन् श्लोके भगवान् श्रीकृष्णः आर्तः जिज्ञासुः अर्थार्थी ज्ञानी चेति चतुर्विधान् भक्तान् प्रदर्शयति। तेषाम् आर्तः जिज्ञासुः अर्थार्थी च सगुणभक्ताः भवेयुः ज्ञानी तु निर्गुणभक्तः भवेत्। भगवद्गीतायां 12ोऽध्याये भक्तियोगे प्रथमश्लोके ये सततयुक्ताः भक्ताः मां भगवन्तं सगुणब्रह्मं पर्युपासते तथा च ये अक्षरम् अव्यक्तं निर्गुणब्रह्मम् उपासते तेषां के योगवित्तमाः इति पृष्ट्वा भक्तानां सगुणभक्तः निर्गुणभक्तः इति द्वौ भक्तौ इति प्रदर्शितम्। सगुणभक्तानां साधनं कर्मयोगः इति उक्त्वा निर्गुणभक्तानां ज्ञानयोगः उच्यते। सगुणभक्तिः अपरा भक्तिः निर्गुणभक्तिः परा भक्तिः। भगवद्गीतायां 12ोऽध्याये एव अद्वेष्टा सर्वभूतानाम् इत्यारभ्य पराभक्तानां ज्ञानलक्षणं कथ्यते। तद्यथा सर्वभूतानाम् अद्वेष्टा इत्यादयः। एवं ज्ञानिनः पराभक्तिः कर्मयोगिनस्तु अपराभक्तिः इति उक्तम्। भक्तिः इति पदस्य श्रुतिप्रमाणमपि दृश्यते। यथा मधुरा भगिनी पूर्वम् उक्तवती यस्य देवे पराभक्तिः इति श्वेताश्वतरोपनिषदि पराभक्तिः उक्ता।
एवम् अपराभक्त्या कर्मयोगेन साधन चतुष्टय सम्पन्नाधिकारी भूत्वा ज्ञानेन अज्ञाननिवृत्तिं प्राप्य संसारात् मुक्तो भवति। एवं पराभक्तः ज्ञानी संसारं पीत्वा ब्रह्मानन्दम् इहैव प्राप्नोति। एवम् अद्वैत वेदान्त दृष्ट्या शांकर भाष्य अधिकृत्य भक्तिः यथाशक्ति यथामति प्रदर्शिता। नमस्कारः। Thank you very much, Ms. Shanmugapriya. She had presented the bhakti from Shankara Bhashya, from the perspective of Shankara Bhashya, both Saguna Bhakti and Nirguna Bhakti, and she very beautifully brought out the 4 types of bhaktas, of which the first 3 are can be classified as a Saguna Bhakta and the Jnani Bhakta as the Nirguna Bhakta. But one thing that Lord Krishna promises in the Gita, whatever type of bhakti you may follow, whatever type of bhakta you are, sa na pranashyati. That is the ground factor in this whole concept of bhakti in our Indian tradition. Thank you.